सर्वेभ्यः नमो नमः। वयं राजकीय बाल माध्यमिक विद्यालयस्य मुकुन्दपुर ग्रामस्य दैली नगरस्य अष्टमी कक्षाया छात्रा स्मः। वयं भवतां समक्षे भगवद्गीतां गायामः। ध्यायतो विषयान् पुंस संगस्ते सुपजायते संगात् संजायते काम कामात् क्रोधो विजायते क्रोधात् भवति सम्मोह सम्मोहा स्मृति विक्रम स्मृतिरंसाद बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेष वियुक्तस्तु विषयानिन्द्रियश्चरन् आत्मवश्यर्विधेयात्मा प्रसादम् अधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते सङ्गक्षेत्रसोयासु बुद्धिपरे अवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयता शान्ति अशान्तस्य कुतः सुखम् आपूयमाणम् अचलम् धन्यवादः।